शतावरी यज्ञयेमा पुनीतां बृहद्भिः सवितस्त्रिभिः वरिशिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतगं रसं सर्वगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संभृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सहमा पुनातु सोमः स्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। स्वादुनाः देव्राणामृताः ममृतेन मधुमते मधुमता सृजामि सज्ज सोमेन सोमस्य श्वेभ्याहं पच्चस्व सरस्वत्यै पच्चस्वेन्द्राय शुक्राम्नेः पच्चस्व पारेतोषिं जदा सुतज्ञ सोमाय उत्तमज्ञ हवेः धन्वायो नर्यो अप्सन्तर सुषावसो वायो कोद पवित्रेण अप्रां सोमो अतिद्रुतः इन्द्रस्य युज्यः सखाः वायो पोतः पवित्रेण प्रत्यं सोमो अतिद्रुतः इन्द्रस्य युज्यः सखाः पुनाते परश्रुतज्ञ सोमज्ञ सूर्यस्य दुहिता कारेण शश्वततनां ब्रह्मक्षत्रं पावते तेज इन्द्रियज्ञ सुराय सोमसुत आसोतमदाय शुक्रेण देवदेवताप्यब्रध्यरसेनान्यजमानाय धेहे त्ववेदङ्गयवमन्तो यवञ्चिद्यथादान्त्यानुपूर्वं वियोया इह हेषां गृणहि भोजनान्ये बर्हिषो नमा उक्तिर्न जग्मुः
उपयामगृहेतोऽस्यश्विभ्यां द्वेषते यो निर्माद्वेभ्यां उपयामगृहेतोऽस्यश्विभ्यां त्वा सरस्वत्यै पेन्द्राय त्वा सुत्राम्णे केषते यो निस्तेजसे त्वा वीर्याय त्वा बलाय त्वा नानाहिवान् देवहे तज्ञ सदस्कृतं मासज्ञ सृक्षाथां परमे व्योमन् सुरा त्वमसे सुष्मिने सोम एष माहिज्ञ से स्वाञ्योने मा विसन्ते उपयामगृहेतोऽस्याश्विनं तेजः सारस्वतं वीर्यमैन्द्रं बलम् केषते यो निर्मोदाय त्वानन्दाय त्वामहसे त्वा तेजोऽसि तेजोमये देहि वीर्यमसि वीर्यं मये देहि बलमसि बलं मये देह्योजस्योजो मये देहि मन्युरसि मन्युं मये देहि सहोऽसि सहो मये देहि व्याघ्रं विशोचिको भौर्गं च रक्षते शेनं पाततृणग्सिग्हग्सेमं पात्वग्सह यदा पिपेष मातरं पुत्रः प्रमोदितो भयम् एतत्तदग्न अनृणो भवाम्यादौ पितरौ मया सम्प्रचस्थसम्मा भद्रेण वृन्दा विप्रचस्थविमा पापेन वृन्दा देवा यज्ञमादन्वत भेषजं भिषजाश्विना वाचा सरस्वती भिषगिन्द्रो येन्द्रियाणि दधतः दीक्षायै रूपज्ञसष्पाणि प्रायणे यस्य तोक्माने क्रयस्य रूपज्ञ सोमस्य लाज सोमाज्ञसवो मधु आदित्यरूपं मासारं महावीरस्य नग्नहो रूपमुपसदामेतत्तिस्रारात्रिस्वरासुता सोमस्य रूपं क्रेतस्य परिश्रुत्परिषिच्यते अश्वेभ्यां दुग्धं भेषजमिन्द्र येन्द्रज्ञ सरस्वत्याम् आसन्दे रूपज्ञ राजासन्द्यै वेद्यै कुम्भे सोराधाने अन्तर उत्तर वेद्यारूपङ्गारोतरोऽभिषक् वेद्या वेदे समाप्यते बर्हिषा बर्हिरिन्द्रियम् यूपेन यूपाप्यते प्रणेतो अग्निरग्निना हविर्धाने यदश्विनाग्नेः ध्रयत्सरस्वती इन्द्रायेन्द्रज्ञ सदस्कृतं पत्नीशालङ्गार्हपत्यः प्रेषेभ्यः प्रेषाणाप्नोत्याप्रेभिराप्रेर्यज्ञस्य प्रयाजेभिरनुयाजान्वषट्कारेभिराहुतिः पशुभ्यः पशूनाप्नोति पुरोल्लाशेर्हवेज्ञस्य छन्दोभिरुग्धा शस्त्राणि साम्नावभृत आप्यते इळाभिर्भक्षानाप्नोति सूक्तवाकेनाशिषः छन्दोभिः सामिधेनेर्याज्याभिर्वषट्कोरान्
धानाकारम्भसक्तावः परे वापः पयो दधि सोमस्य रूपज्ञ हविष आमिक्षा वाजिनं मधु धानानाज्ञरूपं कुवलम्बरे वापस्य गोधूमाः सक्तो नाज्ञरूपं बदरमुपवागाकरम्भस्य पयसरूपं यद्यवादध्नो रूपं कर्कन्धूने सोमस्य रूपं वाजिनग् सौम्यस्य रूपमामिक्षा आश्रावयत स्तोत्रिया प्रत्याश्रावो अणुरूपः यजते धायारूपं प्रगधाये यजमः अर्धरचैरुग्धानाज्ञरूपं पदैराप्नोति निविदाः प्रणवे शस्त्राणाज्ञरूपं पयसा सोमाप्यते अश्वेभ्यां सवनमिन्द्रेणेन्द्रं माध्यं दिनं वैश्वदेवज्ञ सरस्वत्या तृतीयमाप्तज्ञ सवनम् वायव्यैर्वायव्यान्याप्नोति शतेन द्रोणकलशम् कुम्भेभ्यामभ्रणसुते स्थालेराप्नोति यजर्भिराप्यन्ते ग्रहे स्तोमाश्च विष्टोतिः छन्दोभिरुग्धा शस्त्राणि साम्नावभृथ आप्यते इळाभिर्भक्षानाप्नोति सोक्तवाकेनाशिषाः संयुनाः पत्नी संयजन् समिष्ट यजुषा संज्ञस्था व्रतेन दीक्षामाप्नोति दीक्षयाप्नोति दक्षिणाम् दक्षिणा श्रद्धामाप्नोति श्रद्धया सत्यमाप्यते एतावद्रूपं यज्ञस्य यद्देवैर्ब्रह्मणा कृतं तदेतत्सर्वमाप्नोति यज्ञ सौहोत्रमणि सुते सुराबन्धं बर्हिषदज्ञ सुवीरं यज्ञज्ञ हिन्वन्ति महिषा नमोभिः दधाना स्वमं दिवि देवता सुमदेमेन्द्र यजमाना स्वर्गाः यस्ते रसः संभृत ओषधीषु सोमस्य सूक्ष्म सुरया सुतस्य तेन जिन्व यजमानं मदेन सरस्वतीमश्विना इन्द्रमग्निम् अश्विना नमोचेर सुरादधि सरस्वत्यसो नादिन्द्रियाय इमन्तज्ञ शुक्रं मधो मन्तमिन्दुज्ञ सोमज्ञ राजानमिह भक्षयामि यदत्र रिक्तज्ञ रसेन सुतस्य यदिन्द्रो अपि भक्षचेभिः अहं तदस्य मनसा शिवेन सोमज्ञ राजानमिह भक्षयामि पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षं पितरो मे मदन्त पितरो ते द्रपन्त पितराः पितरश्वं दध्वम्
पुनन्तो मा पितरः सौम्यासः पुनन्तो मा पितामहः पुनन्तः प्रपितामहः पवित्रेण शतायुषा पुनन्तो मा पितामहः पुनन्तः प्रपितामहः पवित्रेण शतायुषा विश्वमायुर्व्यश्नवै अग्न आयो अग्निशपवस आसुवोर्जमिषञ्जनः आरे बादस्वदुच्छुना पुनन्तो मा देवजना पुनन्तो मनसा धियाः पुनन्तो विश्वा भूतानि जातवेदः पुनेहि मा पवित्रेण पुनेहि मा शुक्रेण देवदेद्यात् अग्ने क्रत्वा क्रतोऽग्रण यत्ते पवित्रमर्चिष्यग्ने विदधमन्तरा ब्रह्मतेन पुनेहि मा उभाभ्यां देव सविदः पवित्रेण सवेन च मां पुनेहि विश्वतः वैश्वदेवे पूर्णते देव्यागत्यस्यामिमा भक्त्या तन्वो वेदपृष्ठाः तया मदं तस्सधमा देशवयज्ञस्याम पतयोरयीनाम् ये समानाः समानसः पितरो यमराज्ये तेषां लोकस्वधानमो यज्ञो देवेषु कल्पताम् ये समानाः समानसो जीवा जीवेषु मामकोः श्रेर्मयि कल्पतामस्मिन् लोके शतज्ञसमाः श्रुते अशृणवं पितॄणामहं देवानामुतमर्त्यानां ताभ्यामिदं विश्वमे जत्समेति यदन्तरा पितरं मातरं च इदग्हविः प्रजननं मे अस्तु दशभिरग्न सर्वगणज्ञस्वस्तये आत्मसने प्रजासने पशुशने लोकशन्य भयशने अग्नः प्रजां बाहुलां मे करोत्वन्नं पयोरेतो अस्मासु धत्ता उदीरतामवर उत्परासवन्मध्यमा पितरः सौम्यसाः असूय इयुरवृकारतज्ञास्तेनो वन्दो पितरो हवेषु त्वग्सोमप्रचेकितो मनीषा त्वग्रज्येष्ठ मनोनेषि पन्था तव प्रणीते पितरो न इन्दो देवेषु रत्नमभजन्त धीराः त्वया हि न पितरः स्वमपूर्वे कर्माणि चक्रुः पावमान धीराः वन्वन्नवातः परिधिज्ञरपोर्णवीरभिरश्वेर्मघवा भवानः त्वग्सोमपितृभिः संविधानो नोद्यावा पृथिवी आददन्था तस्मै त इन्दो हविषा विधेम वयज्ञस्याम पतयोरयीनाम् बर्हिषदः पितर ऊत्यर्वागिमा वो हव्याजग्रमा युषध्वम्
त आगतावसन्त मे नाधानश्चयोरपोदधाता पाहोताः पितरः सोम्यासो बर्हिष्येषु निधिषु प्रियेषु त आगमन्तु त इह श्रुवन्त्वधिब्रुवन्तु ते वन्त्वस्मान् आहं पितॄन् स्वविदत्रां अवेत्से न पातं च विक्रमानं च विष्णोः बर्हिषदो ये स्वधया सुतस्य भजन्त पित्वस्त इहागमिष्ठाः अग्निष्वात्ताः पितर येह गच्छत सदः सदः सदत सुप्रणीतयः अत्ताः वेज्ञषि प्रयतानि बर्हिष्यथारयज्ञ सर्ववीरन्दधातना आयन्तु नः पितरः सोम्यासोऽग्निष्वात्ताः पथिदेवयानेः अस्मिन् यज्ञे स्वधया मदन्तोऽधिब्रुवन्तु ते वन्त्वस्मान् ये अग्निष्वात्ता ये अनग्निष्वात्ता मध्ये दिवस्वधया मादयन्ते तेभ्यः स्वरालसो नीतिमेतां यथा वशं तन्वं कल्पयाति अग्निष्वात्तान् ऋतुमतो हवामहे नारासज्ञ से सोमपीठं य आशु तेन विप्रासस्वहवा भवन्तो वयज्ञस्यामपतायोरयीणाम् आज्जानो दक्षिणतो निषद्ये मयि यज्ञमभिगृह्णीत विश्वे माहिज्ञशिष्टपितरः केनचिन्नो यद्वा आगः पुरुषता कामा आसीनासो अरुणेनामुपस्थे रयन् धत्तदासुषे मर्त्याय पुत्रेभ्यः पितरस्तस्य वस्वप्रयच्छत त इहोर्जं दधाता यमग्नगव्यवाहनत्वं चिन्मन्यसे रयम् तन्नो गेर्भिश्रवायं देवतापानयायुजम् यो अग्निः कव्यवाहनः पितॄन् यक्षधृता वृधाः प्रदोहव्याने वोचते देवेभ्यश्च पितृभ्यः त्वमग्न ईलितो जातवेदो वा अड्ढव्याने स्वरभेने कृत्वे राधा पितृभ्यः स्वधयाते अक्षण्णद्धित्वं देव प्रयताः वेज्ञषे इदं पितृभ्यो नमो अस्मद्य ये पूर्वासो य उपारास ईयुः ये पार्थिवे रजस्यानिषत्ता ये वा नूनग् सुवृजनाः सुभिक्षु ये चेह पितरो ये जनेघयाग्श्च विद्मया ओचन प्रविद्मा त्वं वेधयदिते जातवेदस्वधाभिर्यज्ञ सुकृतं अथ यथा नः पितरः परास प्रत्नासो अग्नऋतमाजुषोर्णाः सुचेदयन्ते धेति मुग्धसा सक्षामा भिन्दन्तो अरुणिरपवृन् वसन्तस्त्वा निधेमह्युसन्तस्त्वमे धीमहि उषन्नो शत आवाह पितॄन् हविषे अत्तवे अपां फेनेन नमोचे शिर इन्द्रोदवर्तयः
पायदजाय स्पृधाः सोमो राजामृतज्ञ सुतर्जिषेणाजहान् मृत्युम् ऋतेन सत्यमिन्द्रियं विपानग्न शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु अभ्यक्षीरं व्यापिबत्कृङ्गाङ्गिरसो धिया ऋतेन सत्यमिन्द्रियं विपानग्न शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु सोमामध्यो व्यापिबच्छन्दसा हग्शशोचिषत् ऋतेन सत्यमिन्द्रियं विपानग्न शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु अन्नात् परिश्रुतो रसं ब्रह्मणाव्य पिबक्षत्रं वयस्वमं प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानग्न शुक्रमन्दस इन्द्रस्येन्द्रियमिदं वयोमृतं मधु रेतो मोत्रं विजाहाति योनिं प्रविशदिन्द्रियम् गर्भो जरायुणावृत उल्बञ्जहाति जन्मना ऋतेन सत्यमिन्द्रियं विपानग्न शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु दृष्ट्वा रूपे व्याकारोत् सत्यानृते प्रजापतिः अश्रद्धामनृते दधात् श्रद्धाज्ञ सत्ये प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानग्न शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु वेदेन रूपे व्यापिबत्सुतासुतौ प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानग्न शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु दृष्ट्वा परिश्रुतो प्रसज्ञ शुक्रेण शुक्रं व्यापिबत्पयस्वमम् प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानग्न शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु शीर्षेण तन्त्रं मनसा मनीषिण ऊर्णश्रोत्रेण कवयो वयन्ति अश्विना यज्ञज्ञ सविता सरस्वतेन्द्रस्य रूपं वरुणभिषज्यन् तदस्य रूपममृतज्ञ सचेभिस्तिस्रो दधुर्देवतासज्ञररत्नाः लोमानसष्पैर्बहुधानतोक्माभिस्त्वगस्य माज्ञसमभवन्नलजाः तदश्विना भिषजा रुद्रवर्तने सरस्वते वयति पेशो अन्तरम् अस्थे मज्जानं मासरे कारोत्तरेण दधातो गवान् त्वचे सरस्वती मनसा वैशलं वसुना सत्याभ्यां वयति दर्शतं वपुः रसं परिश्रुता नरोहितन्नग्नहुर्धेरससारन्नवेमा पयसा शुक्रममृतं जनित्रज्ञसुरय मूत्राज्जनयन्तरेताः अपामादिं दुर्मतिं बाधमाना ओवध्यं वातज्ञ सबुवन्तदोरात्
इन्द्रश्रुत्रमा हृदयेन सत्यं पुरोळाशेन सभिता जजान यकृत्क्लोमानं वरुणभिषज्यन्मतस्ने वायुव्यैर्न मेनातिपित्तम् आन्द्राणि स्थालेर्मधुपिण्वमाना गुदा पात्राणि सुदुघनधेनुः शेनस्य पत्रन्न प्लेहा सचेभिरासन्ति नाभिरुदरन्न माता कुम्भो वनिष्ठुर्जनिता शचेभिर्यस्मिन्नग्रे योऽन्यां गर्भो अन्तः प्लाशव्यक्तशतधार उत्सोदुहेन कुम्भे स्वधां पितृभ्यः मोघाग्ञसदस्य शिर इत्सतेन जिह्वा पवित्रमश्विना सन् सरस्वती चप्पन्नपायोर्भिषगस्य वालो वस्तिर्नशेपो हरसातरश्वे अश्वेभ्यां चक्षुरमृतङ्ग्रहाभ्यां छागेन तेजो हविषा श्रुतेन पक्ष्माणि गोधूमे क्वबाले ऋतानि पेशो न शुक्रमसीदं वसाते अविर्नमेषो न शिवीर्याय प्राणस्य पन्था अमृतोग्रहाभ्याम् सरस्वत्यपवाकेर्व्याचन्मस्यानि बर्हिर्बदरेर्जजान इन्द्रस्य रूपज्ञशतमानमायुश्चन्द्रेण ज्योतिरमृतं दधानाः सरस्वती योऽन्यां गर्भमन्तरश्वेभ्यां पत्नी सुकृतं बिभर्ति अपाज्ञरसेन वरुण तसाम्नेन्द्रज्ञश्रियै जनयन् अप्सुराजा तेजः पशूनाग्हविरिन्द्रियावत्परिश्रुता पयसा सारघं मधु अश्वेभ्यां दुग्धं विषजा सरस्वत्या सुता सुताभ्यः अमृतः सोम इन्दुः ओम श्री गुरुभ्यो नमः हरिः ओम पृश्यते ए देवी इहि आपः अपा अन्नपात इति आहायत वः मेध्यं यज्ञियं सदेवमिति सा देवं तत् वः मा अवेति क्रमिशम् इति आह इति वावा एतत् आह अच्छिन्नं तन्तम् अच्छिन्नं तन्तुं पृथिव्याः अन्विति गेशम् इति आह सेतुम् एव कृत्वा अतीति एति देवाः वै देवयजनमिति देवायजनम् अध्यवसायेत्यधि अवसाय दिशः न प्रेति अजानन्नेते अन्यः अन्यं प्रेति अधावन् त्वया प्रेति नाम त्वया इति ते अदित्या समिति अध्रियन्त त्वया प्रेति जानाम इति सा अब्रवीत् वरं वृणे मत्प्रायना इति मत् प्रायनाः एव वः यज्ञाः मदुदयना इति मत् उदयनाः असन् इति तस्मात् आदित्यः प्रायणीय इति प्रायणीयः यज्ञानाम् आदित्यः उदयनीय इत्युत अयनीयः पञ्चा देवताः यजति पञ्चादिशः दिशां प्रज्ञा अत्या इति प्राज्ञात्यै अथो इति पञ्चा अक्षरेति पञ्चा अक्षरा पङ्क्तिः पाङ्क्तः यज्ञः यज्ञम् एव अवेति रुन्धे एपथ्यां स्वस्तिम् अयजन् प्राचीम् एव तया आदिशं प्रेति अजानन् अग्निना दक्षिणा सोमेन प्रतीचीं सवित्रा उदीचीम् अदित्या ऊर्ध्वां पथ्यां स्वस्तिम् यजति प्राचीम् एव तया आदिशं प्रेति जानाति पथ्यां स्वस्तिम् इष्ट्वा अग्निशोमावित्यग्नि सोमौ यजति चक्षुषि इति वै एते इति यज्ञस्य यत् अग्निशोमावित्यग्नि सोमौ
ताभ्याम् एव अन्विति पश्यति अग्निशोमावित्यग्नि सोमौ इष्ट्वा सवितारं यजति सवितृप्रसूत इति सवितृप्रसूतः एव अन्विति पश्यति सवितारम् इष्ट्वा अदितिं यजति इयं वै अदितिः अस्याम् एव प्रतिष्ठायेति प्रतिष्ठाय अन्विति पश्यति अदितिम् इष्ट्वा मारुतिम् ऋचम् अन्विति आह मरुतः वै देवानाम् इषः देवविषमिति देवविषं खलु वै कल्पमानम् मनुष्यविषमिति मनुष्यविषम् अन्विति कल्पते यत् मारुतिम् ऋचम् अन्वाहेत्यनो आह विषां क्लृप्त्यै ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति प्रयाजवदिति प्रयाजावत् अननो याजमित्यननो याजं प्रायणीयमिति प्रायणीयं कार्त्यम् अनो याजवदित्यनो याजावत् अप्रयाजमित्यप्रयाजम् उदयनीयमित्युत अयनीयम् इति इमे वै प्रयाजा इति प्रायाजाः अमी इति अनो याजा इत्यनो याजाः सा एव सा यज्ञस्य सन्ततिरिति सन्ततिः तत् तथा अनाकार्यम् आत्मा वै प्रयाजा इति प्रायाजाः प्रजेति प्राजा अनुयाजा इत्यनु याजाः यत् प्रयाजानिति प्रायाजान् अन्तर्यादित्यन्तः इयात् आत्मानम् अन्तः इयात् यत् अनुयाजानित्यनु याजान् अन्तर्यादित्यन्तः इयात् प्रजामिति प्राजाम् अन्तः इयात् यतः खलु वै यज्ञस्य विततस्येति विततस्य न क्रियते एतत् अन्विति यज्ञः परेति भवति यज्ञं पराभवन्तमिति पराभवन्तं यजमानः अनु परेति भवति प्रयाजवदिति प्रयाजावत् एव अनुयाजवदित्यनुयाजावत् प्रायणीयमिति प्रायणीयं कार्त्यं प्रयाजवदिति प्रयाजावत् अनुयाजवदित्यनुयाजावत् उदयनीयमित्युत अयनीयं न आत्मानम् अन्तरेतीत्यन्तः एति न प्रजामिति प्राजा न यज्ञः पराभवतीति पराभवति न यजमानः प्रायणीयस्येति प्रायणीयस्य निष्कासे उदयनीयमित्युत अयनीयम् अभिनिरिति वपति सा एव सा यज्ञस्य सन्ततिरिति सन्ततिः याः प्रायणीयस्येति प्रायणीयस्य याज्याः यत् ताः उदयनीयस्येत्युत अयनीयस्य याज्याः कुर्यात् पराङ् अमुं लोकम् इति रोहेते प्रमायुक इति प्रामायुकः स्यात् याः प्रायणीयस्येति प्रायणीयस्य पुरोऽनुवाक्या इति पुरः अनुवाक्या आहताः उदयनीयस्येत्युत अयनीयस्य याज्याः करोति अस्मिन् एव लोके प्रतीति तिष्ठति कद्रूः च वै सुपर्णीति सुपर्णी च आत्मरूपयोरित्या आत्मरूपयोः अस्पर्धेताम् सा कद्रूः सुपर्णीमिति सुपर्णीम् अजयत् सा अब्रवीत् तृतीयस्याम् इतः दिवि सोमः तम् एति हरातेन आत्मानं निरति क्रीणीष्व इति इयं वै कद्रूः असौ सुपर्णीति सुपर्णी छन्दागंसि सौपर्णेयाः सा अब्रवीत् अस्मै वै पितरौ पुत्रान् बिभृतः तृतीयस्याम् इतः दिवि सोमः तम् एति हरातेन आत्मानं निरति क्रीणीष्व इति मा कद्रूः अवोचत् इति जगति उदिति अपतत् चतुर्दशाक्षरेति चतुर्दश अक्षरा आसति सा अप्राप्येत्यप्राप्यानीति अवर्तत तस्यै द्वे इति अक्षरे इति अमीयेत अंसा पशुभिरिति पशुभिः च दीक्षया च एति अगच्छत् तस्मात् जगति छन्दसां पशव्यतमेति पशव्यतमा तस्मात् पशुमन्तमिति पशुमन्तं दीक्षा उपेति नमति त्रिष्टुक उदिति अपतत् त्रयोदशाक्षरेति त्रयोदश अक्षरा आसति सा अप्राप्येत्यप्राप्यानीति अवर्तत तस्यै द्वे इति अक्षरे इति अमीयेत
सा दक्षिणाभिः च तपसा च एति अगच्छत् तस्मात् त्रिष्टुभः लोके माध्यन्दिने सवने दक्षिणाः नीयन्ते एतत् खलु वावा तपः इति आहुः यः स्वं ददाति इति गायत्री उदिति अपतत् चतुरक्षरेति चतुः अक्षरा सती अजया ज्योतिषा तम् अस्यै अजा अभीति अरुन्धा सा सोमं च एति अहरत् चत्वारि च अक्षराणि सा अष्टाक्षरेत्यष्टा अक्षरा समिति अपद्यत ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् सत्यात् गायत्री कनिष्ठा छन्दसा सती यज्ञमुखमिति यज्ञमुखं परीति या इति यत् एव अधः सोमम् अहरत् तस्मात् यज्ञमुखमिति यज्ञमुखं परीति ऐत् तस्मात् तेजस्विनी तमेति तेजस्विनी तमा पद्भ्यामिति पत्भ्याम् द्वे इति सवने इति समगृह्णादिति सम् अगृह्णात् मुखेन एकं यत् मुखेन समगृह्णादिति सम् अगृह्णात् तत् अधयत् तस्मात् द्वे इति सवने इति शुक्रवती इति शुक्रवती प्रातः सवनमिति प्रातः सवनं च माध्यन्दिनं च तस्मात् तृतीयसवन इति तृतीयसवने ऋजीशम् अभीति सुन्वन्ति धीतम् इव हि मन्यन्ते आशिरम् अवेति नयति सशुक्रत्वाजेति सशुक्रत्वाज अथो इति समिति भरति एव एनत् तं सोमम् आह्रियमाणमित्याह्रियमाणम् गन्धर्वः विश्वावसुरिति विश्वावसुः परीति अमुष्णात् सः तिस्रः रात्रिः परिमुषित इति परिमुषितः अवसत् तस्मात् तिस्रः रात्रिः प्रीतः सोमः वसति ते देवाः अब्रुवन् स्त्रीकामा इति स्त्रीकामाः वै गन्धर्वाः स्त्रिया निरिति क्रीणामा इति ते वाचं स्त्रियम् एकहायनीमित्येकाहायनीं कृत्वा तया निरिति अक्रीणन् सा रोहित रूपं कृत्वा गन्धर्वेभ्यः अपक्रम्येत्यपक्रम्य अतिष्ठत् तत् रोहितः जन्म ते देवाः अब्रुवन् अपेति युष्मत् अक्रमीत् न अस्मान् उपावर्तत इत्युप आवर्तते वीति ह्वयामहै इति ब्रह्मा गन्धर्वाः अवदन् अगायन् देवाः देवान् गायतः उपावर्ततेत्युप आवर्तत तस्मात् गायन्तं स्त्रियः कामयन्ते एकामुकाः एनं स्त्रियः भवन्ति यः एवं वेद अथो इति यः एवं विद्वान् अपीति जन्येषु भवति तेभ्यः एव ददति उतायत् बहुतया इति बहुतयाः अपीति जन्येषु भवति तेभ्यः एव ददति उतायत् बहुतया इति बहुतयाः भवन्ति एकहायन्येत्येकहायन्या क्रीणाति वाचा एव एनं सर्वया क्रीणाति तस्मात् एकहायना इत्येकहायनाः मनुष्याः वाचं वदन्ति अकूटया अकर्णया अकानया अश्लोणया असप्तशफयेत्यसप्तशफया एव एना क्रीणाति असप्तशफयेत्यसप्तशफया क्रीणाति सर्वया एव एनं क्रीणाति यत् श्वेतया क्रीणीयात् दुश्चर्मेति दुः चर्म यजमानः स्यात् यत् कृष्णया अनुस्तरणीत्यनुस्तरणी स्यात् प्रमायुक इति प्रमायुकः यजमानः स्यात् यत् द्विरूपयेति द्विरूपया वार्त्रघ्नीति वार्त्राघ्निः स्यात् सः वा अन्यं झिनीयात् तं वा अन्यः झिनीयात् अरुणया पिङ्गाक्ष्येति पिङ्गाक्ष्या क्रीणाति एतत् वै सोमस्य रूपं स्वया एव एनं देवतया क्रीणाति तत् हिरण्यम् अभवत् तस्मात् अद्भ्य इत्यतभ्यः हिरण्यं पुनन्ति
ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् सत्यात् अनस्थिकेन प्रजा इति प्राजाः पीयन्त इति प्रावीयन्ते अस्थन्वतीरित्यस्थन्वतीः जायन्ते इति यत् हिरण्यम् घृते अवधायेत्यवधाय जुहोति तस्मात् अनस्थिकेन प्रजा इति प्राजाः प्रेति वीयन्ते अस्थन्वतीरित्यस्थन्वतीः जायन्ते एतत् वै। ओम ज्ञानं विज्ञानं प्रज्ञानं ज्ञानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत्सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपग्स्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः। సతులాల శోభాన పాడరమ్మ చూడరమ్మ సతులాల శోభాన పాడరమ్మ కూడున్నది కూడున్నది పతి చూడి కుడుతనాంచారి చూడరమ్మ సతులాల శోభాన పాడరమ్మ కూడున్నది పతి చూడి కుడుతనాంచారి శోభాని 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 మహాలక్ష్మియట సింగారాలకే మరుదు కాముని తల్లియట చక్కదనాలకే మరుదు శ్రీ మహాలక్ష్మియట సింగారాలకే మరుదు కాముని తల్లియట చక్కదనాలకే మరుదు సోమునితో బుట్టువట సొంపు కళలకే మరుదు సోమునితో బుట్టువట సొంపు కళలకే మరుదు కోమలాంగి ఈ చూడి కుడుతనాంచారి సోమునితో బుట్టువట సొంపు కళలకే మరుదు కోమలాంగి
ఈ చూడి కుడుతనాంచారి చూడరమ్మ సతులాల శోభాన పాడరమ్మ కూడున్నది పతి చూడి కుడుతనాంచారి. కలశాబ్ది కూతురట గంభీరాలకే మరుదు కలపలోకమాతయట దయమరియే మరుదు. కలశాబ్ది కూతురట గంభీరాలకే మరుదు కలపలోకమాతయట దయమరియే మరుదు. జలజ నివాసినియట చల్లదనమే మరుదు. జలజ నివాసినియట చల్లదనమే మరుదు. కొలది మీరా ఈ చూడి కుడుతనాంచారి. జలజ నివాసినియట చల్లదనమే మరుదు. కొలది మీరా ఈ చూడి కుడుతనాంచారి చూడరమ్మ సతులాల శోభాన పాడరమ్మ కూడున్నది పతి చూడి కుడుతనాంచారి. అమరవందితయట అట్టే మహిమయే మరుదు. అమృతము చుట్టమట ఆనందాలకే మరుదు. అమరవందితయట అట్టే మహిమయే మరుదు. అమృతము చుట్టమట ఆనందాలకే మరుదు. తమితో శ్రీ వెంకటేశు తానే వచ్చి పెండ్లాడే. తమితో శ్రీ వెంకటేశు తానే వచ్చి పెండ్లాడే. కొమెర వయస్సు ఈ చూడి కుడుతనాంచారి. తమితో శ్రీ వెంకటేశు తానే వచ్చి పెండ్లాడే. కొమెర వయస్సు ఈ చూడి కుడుతనాంచారి. పాదుకాః స్యుః బద్ధం అవేతి దధాతి గర్భాణాం ధృత్యై నిష్టర్క్యం బధ్నాతి ప్రజానామితి ప్రజానాం ప్రజననాయేతి ప్రజననాయ వాక్ వై ఏషా. యత్ సోమక్రయనీతి సోమాక్రయనీ జూః అసి ఇతి ఆహ. యత్ హి మనసా జబతే తత్ వాచా వదతి ధృతా మనసా इति आह. मनसा हि वाक् धृता जुष्टा विष्णवे इति आह. यज्ञः वै विष्णुः यज्ञाय एव एनां जुष्टां करोति तस्या आहाते. सत्यसवस इति सत्या सवसः प्रसव इति प्रसवे इति आह. सवितृप्रसूतामिति सवितृप्रसूताम् एव वाचम् अवेति रुन्धे. काण्डे काण्ड इति काण्डे काण्डे वै क्रियमाणे यज्ञं रक्षागुंसि जिघागुंसन्ति. एषः खलु वै अरक्षो हत इत्यरक्षः हतः पन्था आह. यः अग्नेः च सूर्यस्य चक्षुः एति अरुहम् अग्नेः अक्ष्णः कनीनिकाम् इति आह. यः एव अरक्षो हत इत्यरक्षः हतः पन्था आहातं समारोहतीति सम् आरोहति. वाक् वै एषा यत् सोमक्रयनीति सोमाक्रयनी चित् असि मना असि इति आह. शास्ति एव एनाम् एतत् तस्मात् शिष्टाः प्रजा इति प्राजाः जायन्ते.
एचित् असि इति आह यत् हि मनसा चेतयते तत् वाचा वदति मना असि इति आह यत् हि मनसा अभिगच्छतीत्यभिगच्छति तत् करोति धीः असि इति आह यत् हि मनसा ध्यायति तत् वाचा वदति दक्षिणा असि इति आह दक्षिणा हि एषा ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ Oh